नमः सर्वेभ्यः। अद्य व्याकरणशास्त्रप्रवेशकक्षायाः 53तमं दिनम्। अस्तु, एकवारं गतकक्षायाः पाठं स्मृत्वा वयम् अग्रे गच्छामः। तत्र गतकक्षायां वयं कानिचन सूत्राणि वयं दृष्टवन्तः। अत्र अतो रोरप्लुतादप्लुते हसि च इत्येताभ्यां सूत्राभ्यां तत्र रु इत्यस्य उत्वं भवति। तथा भो भगो अघो अपूर्वस्य योषि इत्यनेन रु इत्यस्य यत्वं भवति। तथा यकारस्य क्वचित् विकल्पेन लोपः भवति इत्यपि दृष्टम्। तत्र अच् परे विकल्पेन लोपशाकल्यस्य इत्यनेन विकल्पेन लोपः भवति। हलि परे तत्र हलि सर्वेषाम् इत्यनेन नित्यं यकारस्य लोपः भवति इत्यपि दृष्टम्। अत्र एतावता तत्र विसर्गसन्धेः प्रायशः सर्वाणि सूत्राणि समाप्तानि। तथापि अत्र पञ्चसूत्राणि अवशिष्टानि सन्ति। रौरि द्रालोपे पूर्वस्य दीर्घोणः पुनः एतद्धतोः पुनः सोचि रोस्वि। तानि सूत्राणि वयं क्रमशः अद्य पश्यामः। अत्र अतो रोरप्लुतादप्लुते हसि च उभयत्रापि ह्रस्व अकारात् परं यत्र रु भवति ततः परं यत्र ह्रस्व अकारः वा मृदुव्यञ्जनं वा भवति तत्र रु इत्यस्य उकारादेशः इति उच्यते। तथा भो भगो अघो पूर्वस्य योषि इत्यत्रापि इत्यत्र ह्रस्वकारात् परमेव न ह्रस्वकारः वा दीर्घ आकारः वा अत्र उभयोः अथवा उभयोः अपि अत्र स्वीकारः भवति। अतः तादृश अवर्णात् परं यत्र रु भवति ततः परं यत्र अश्वर्णः भवति, अश्वर्णो नाम अच्वर्णाः तथा मृदुव्यञ्जनानि यत्र भवन्ति तत्र यत्त्वं भवति इति दृष्टम्। अत्र रामै आगच्छति इत्येवं। पुनः तत्र लोपशाकल्यस्य इत्यनेन सूत्रेण तत्र विकल्पेन अचि परे विकल्पेन लोपः भवति। उदाहरणं राम आगच्छति अथवा रामय आगच्छति इति रूपद्वयम्। हलि परे तत्र नित्यं लोपः भवति इत्यपि दृष्टं हलि सर्वेषाम् इत्यनेन। अतः रामै गच्छन्ति इत्यत्र रामाय गच्छन्ति इत्यत्र रामा गच्छन्ति इति रूपं भवति दृष्टम्। तथा तत्र कानिचन उदाहरणानि अपि दृष्टानि। तथा वयम् अग्रिमं भागं वयं प्रविशामः। इदानीम् अग्रिमं सूत्रं रोरि ढ्रालोपे पूर्वस्य दीर्घोणः। अत्र एताभ्यां सूत्राभ्यां किं भवति, तत्र रेफस्य लोपः भवति। अत्र सूत्रद्वयम् अस्ति, परन्तु अत्र यद्यपि सूत्रद्वयम् अस्ति तत्र सूत्रद्वयमपि युगपत् एव तत्र सर्वदा कार्यं कुर्यात्। अतः रोरि इत्यनेन यत्र कार्यं भवति तत्रैव ढ्रालोपे पूर्वस्य दीर्घोणः इत्यस्यापि कार्यं भवति। अत्र यत्र अतो रोरप्लुतादप्लुते हसि च इत्यत्र द्वयोः एकं सूत्रं तत्र कार्यं कुर्यात्, परन्तु अत्र रोरि इत्यस्य कार्यं प्रथमं भवति चेत् ततः परं ढ्रालोपे पूर्वस्य दीर्घोणः इत्यस्य कार्यमपि भवितुम् अर्हति। अतः रोरि अथवा ढ्रालोपे पूर्वस्य दीर्घोणः तथा नास्ति, रोरि प्लस् ढ्रालोपे पूर्वस्य दीर्घोणः अपि भवितुम् अर्हति इति तथा चिन्तनीयम् अत्र। अस्तु, इदानीम् अत्र एताभ्यां सूत्राभ्यां रेफस्य लोपः भवति। कुत्र भवति इति पश्यामः। अत्र रोरि इति दृष्ट्वा एव अवगम्यते रः रि इति पदद्वयं, पुनः लोपः इत्यस्य अनुवर्तनम्। अत्र किम् अवगम्यते, रः इत्यनेन रेफस्य इति अर्थः। रेफे परे, अत्र देयर इस् अ स्ट्रोक् मिसिंग्, रेफे परे इति रि इत्यस्य अर्थः। पुनः लोपः भवति, इत्युक्ते रेफस्य लोपः रेफे परे भवति। कः अर्थः, यत्र रेफद्वयं भवति, रेफः प्लस् रेफः, तदानीं प्रथमस्य रेफस्य लोपः भवति अनेन सूत्रेण।
उदाहरणं सरलमेव सूत्रम्, अत्र अधिकं चिन्तनीयं नास्ति. So if you get two rephas next to each other, then we'll drop one repha. So तथा पश्यामः चेत् अत्र रेफात् अयं क्रमः भवति इति कारणेन अत्र रेपः पदान्ते भवितुमर्हति. ततः परम् अयं रेपः प्रायशः प्रातर् पुनर् अन्तर् स्वर् इत्येतेषु शब्देषु यः रेपः अन्ते विद्यते सः रेपः भवितुमर्हति, अथवा ससुषरुः इत्यनेन विहितस्य ऋत्वस्य रेपः अपि भवितुमर्हति. सो पदान्ते कश्चन रेपः, ततः परम् अग्रिमपदस्य आरम्भे रेपः अस्ति, तदानीमेव रौरि इत्यस्य कार्यं भवितुमर्हति. So repa at the end, that may be due to one of these words, or it may be from the sasasharuhu, from rutvam, that repa could have happened. तथा पश्यामः चेत् अत्र उदाहरणं पुनर् रमते इति स्वीकुर्मः. तत्र पुनर् रमते इत्येव तत्र आरम्भस्थितिः, पुनःस्थितिः न भवति. पुनर् प्लस् रमते, अत्र रेफद्वयोः संहिता. तदानीं प्रथमस्य रेफस्य लोपः भवति, अतः पुनः रमते इति रूपं. पुनः स्मरन्तु, एतद् मध्यस्थं रूपमेव, अन्तिमं रूपं नास्ति. तथा हरिर् रम्यः, अत्र हरिर् इत्येतत् तु हरिस् रम्यः इति आरम्भस्थितिः. तत्र पुनः ससुषरुः हरिरु रम्यः, पुनः तस्य लोपः, अतः हरिर् रम्यः. इदानीं रेफद्वयस्य उपस्थितिः, तदानीं तत्र प्रथमस्य रेफस्य लोपः, अतः हरि रमते इति रूपम्. पुनः शम्भुर् राजते, अत्रापि शम्भुस् राजते, अत्रापि सकारान्तं पदमेव. पुनः ससुषरुः शम्भुरु राजते, पुनः तस्य लोपः शम्भुर् राजते, ततः परं रोरि शम्भु राजते. तत्र किम् अभवत्, तत्र रेपस्य लोपः अभवत्, तथा रेपस्य लोपः रोरि इत्यनेन रेपस्य लोपः भवति. इदानीम् अग्रे इतोपि एकं सूत्रं पश्यामः. ढ्रालोपे पूर्वस्य दीर्घोणः इत्यत्र 4 पदानि सन्ति. ढ्रालोपे नाम लोपात् परं ढकारे परे रेफे परे इति अर्थः. इत्युक्ते अर्थमग्रे पश्यामः. ढ्रालोपे पुनः पूर्वं विद्यमानस्य अणः अण्वर्णस्य, अत्र अ इ उ वर्णत्रयाणामेव ग्रहणं भवति. अनुदित्सवर्णस्य तत्रैव परनकारेण ग्रहणं भवति, अन्यत्र सर्वत्र पूर्वनकारेण इति अस्माभिः दृष्टम्. अतः अत्र अनः इत्यत्र अ इ उ इत्येतेषां त्रयाणामेव ग्रहणं भवति. पुनः दीर्घः इति दीर्घादेशः भवति. सो कस्य दीर्घादेशः? पूर्वस्य दीर्घादेशः, पूर्वं विद्यमानस्य दीर्घादेशः. पूर्वं किं विद्यमानमस्ति? अन्वर्णः अस्ति, अतः पूर्वं विद्यमानस्य अन्वर्णस्य दीर्घादेशः भवति. इदानीं कस्मात् पूर्वम् इति चेत् तत्र ढ्रालोपे इत्युक्ते ढकारात् पूर्वम् अथवा रेफात् पूर्वम् इति अर्थः तत्र गम्यते. तन्नाम तत्र एतत् सूत्रस्य कार्यं द्वयमस्ति. एकं कार्यं रोरि इत्यनेन रेफलोपे अस्य सूत्रस्य कार्यं भवति, तथा ढकारस्य अपि लोपः क्वचित् भवति, तद् अस्माकं पाठ्यक्रमे नास्ति. तत्रापि अस्य सूत्रस्य कार्यं भवति. अतः ढ्रालोपे इति उक्तत्वात् तत्र ढकारस्य लोपे तथा रेपस्य लोपे उभयत्रापि पूर्वस्य अण्वर्णस्य दीर्घः भवति इति ज्ञातव्यम्. इदानीम् अस्मिन् प्रसङ्गे अत्र रेपस्यैव लोपः भवति, अतः डकारस्य लोपः कुत्र भवति इति अस्माभिः न चिन्तनीयम्. अतः रेपस्य लोपः अस्माभिः दृष्टं. पुनर्रमते इत्यत्र पुनरमते इत्येवं तत्र रेपस्य लोपः कृतः. इदानीं तत्र रेपस्य लोपः कृतः. इदानीं
रेपः एकः एव रेपः तत्र अवशिष्टः वर्तते। इदानीं तस्मिन् रेफे परे इति अर्थः। अत्र ढ्रालोपे इत्यनेन तत्र यः रेपः अस्ति तस्य रेपस्य अपरं नाम वर्तते ढ्रालोपः इति। किमर्थं? डकारः वा रेपः वा लोपः यस्मात् परम् इति सः रेपः ढ्रालोपः रेपः। अतः इदानीं तत्र पुनः तस्मिन् इति निर्दिष्टे पूर्वस्य इत्यनेन अत्र अवशिष्टः रेपः परनिमित्तं भवति। अतः तत्र ढ्रालोपे इत्यनेन रेफे परे इति अर्थः स्वीक्रियते। अतः रेफे परे पूर्वं विद्यमानस्य अन्वर्णस्य दीर्घादेशः भवति। अत्र पूर्वं कः अन्वर्णः अस्ति, अकारः अस्ति, ह्रस्वः अकारः, तस्य दीर्घादेशः भवति। अतः पुना रमते इति रूपम्। एतत् अन्तिमं रूपं भवति। तथैव अग्रे हरिर्रम्यः इत्यत्र अपि रोरि इत्यनेन रेफस्य लोपः हरि रमते। इदानीं पुनः रेफे परे पूर्वस्य अन्वर्णस्य इकारस्य दीर्घादेशः, अतः ईकारः भवति हरिरमते इति रूपम्। पुनः शम्भुर्राजते इत्यत्रापि शम्भुराजते इति रोरि इत्यनेन रेफस्य लोपः। इदानीं तत्र रेफे परे पूर्वं विद्यमानस्य उकारस्य दीर्घादेशः, अतः शम्भुराजते इति रूपम्। अत्र अणः इति किमर्थम्? अत्र सूत्रे अण् इति किमर्थं दत्तमस्ति चेत् तत्र अकारस्य इकारस्य उकारस्य एव दीर्घादेशः भवेत्। यदि अन्ये अच्वर्णाः भवन्ति चेत् अथवा तेषां दीर्घादेशाः मा भून् इति अर्थः। अत्र उदाहरणं तृढ इति उदाहरणम् अस्माकं पुस्तके अस्ति। अत्र तृह् धातोः त प्रत्यान्ते योजने अत्र तृढ त इति तत्र इत्संज्ञायाः लोपात् परं तृढ थ इति भवति। ततः परं तकारस्य धकारादेशः पुनः अन्येन सूत्रेण भवति। तद् अस्माभिः तत्र तिङन्तप्रकरणे पठिष्यते। अतः तृढ ध इति भवति। पुनः धकारस्य ढकारादेशः अस्माभिः पठितं तत् ष्टुत्वप्रकरणे प्रकरणमस्तेन तत्र धकारस्य ढकारादेशः भवति ष्टुनाष्टुः इत्यनेन। पुनः तत्र इदानीं पश्यामः चेत् तृढ ढ इति अस्ति। यथा रेफद्वयस्य संहितायाम् एकस्य रेफस्य लोपः भवति, तथा ढकारद्वयस्य एकस्य ढकारस्य लोपः भवति। अतः दृढ इति भवति। इदानीम् एकस्य ढकारस्य लोपः कृतः। इदानीम् अत्र ढ्रालोपे पूर्वस्य दीर्घोणः इत्यत्र ढकारस्य लोपे परे अपि दकारस्य लोपे अपि तत्र दीर्घादेशः भवति। अत्र पश्यामः चेत् ऋकारः अस्ति, ऋकारः अण् वर्णः नास्ति, अतः तत्र दीर्घादेशः न भवति। अतः तृढ इति न भवति, तृढ इति भवति। तथा अग्रे वृह् धातोः अपि सा एव प्रक्रिया भवति। क्तान्तं रूपं पश्यामः चेत् वृढ इति भवति। तत्रापि वृढ ढ इति स्थितिः। तत्रापि ढकारस्य लोपः भवति। दकारस्य लोपे अपि तत्र दीर्घः न भवति, यतः ऋकारः अण्वर्णः नास्ति। एतत् उदाहरणद्वयम् अस्माभिः दृश्यते। तत्र अण् इति किमर्थम् अस्ति सूत्रे इति तत्र तृढ वृढ इति उदाहरणं दृश्यते। नमस्ते महोदय। हरिर्रम्यः इति लिखितमस्ति। तत्र हरिरमते खलु, तत् हरिर् प्लस् रमते, हरिरमते, तदनन्तरं हरिरमते। तद् टङ्कनदोषः। अत्र हरिरम्यः, हरिरम्यः, हरिरम्यः। अत्र रमते इति पूर्वतनवाक्यात् तत्र स्वीकृतं वर्तते। क्षम्यताम्। धन्यवादः। पुनः मिलिष्यामः।